नमो नमः। अधुना एकं चिन्तनं प्रस्तूयते। मनीषिण सन्ति न ते हितैषिण, हितैषिण सन्ति न ते मनीषिणः। सुहृत् च विद्वान् नापि दुर्लभो नृणां, यथौषधं स्वादु हितं च दुर्लभम्। अत्र मनीषिणः सन्ति न ते हितैषिणः, बहवः विद्वांसः सन्ति ये हितं न आचरन्ति। एतादृशाः विद्वांसः अपि सन्ति, ते स्वकीयं हितं साधयन्ति, अन्येषां न साधयन्ति, आत्मकेन्द्रिकाः भवन्ति। हितैषिणः सन्ति न ते मनीषिणः, अनेके सन्ति ये अपरेषां हितं साधयन्ति किन्तु विद्वांसः न सन्ति। भाग्येन तैः विद्या न प्राप्ता, विद्वत्ता तेन न प्राप्ता, ते किं करिष्यन्ति? परन्तु ते हितैषिणः सन्ति। सुहृत् च विद्वानपि दुर्लभो नृणां, सत्यमेव सुहृत् च विद्वान्, कः अपि विद्वान् भवेत्, सहृदयः अपि भवेत्, अर्थात् सहृदयः हृदयवान् विद्वान्, एकः मनुष्यः विद्वान् अपि भवति, हृदयवान् अपि भवति, करुणावान् दयावान् भवति, एतादृशः जनः मनुष्येषु विरलः। अर्थात् एकस्मिन् मनुष्ये विद्वत्ता सहृदयत्वं विरलत्वं वर्तते इति, अस्मिन् संसारे सहृदयाः विद्वांसः, सहृदयाः विद्वांसः च, एताभ्यां द्वाभ्यां गुणैः विभूषिताः जनाः न प्राप्यन्ते। यदि सहृदयाः जनाः विद्वांसः भवेयुः, अहो कीदृशं विचित्रं, कीदृशं सुन्दरतमं तत्त्वं, महदाश्चर्यम्। एतादृशाः जनाः न प्राप्यन्ते महीमण्डले, अर्थात् विरलाः तेषां संख्या। सहृदयाः जनाः यदि विद्वांसः भवेयुः, चिन्तयन्तु, समाजः प्रगतिं करिष्यति, समाजस्य दुःखं लाघवं भविष्यन्ति, लाघवं भविष्यति। ते न केवलम् आत्मनः विषये चिन्तयन्ति, परार्थसेवा ते अधिकं कुर्वन्ति। यथौषधं स्वादु हितं च दुर्लभम्, तथा संसारे औषधं कटु एव प्राप्यते, न तु रुचिकरं प्राप्यते, तत् सेवित्वा वयं रोगमुक्ताः भवेम। परन्तु एतादृशाः विरलाः औषधं वर्तते यत्र सुस्वादुत्वं वर्तते, पुनश्च निरोगित्वं वर्तते, तस्य औषधस्य सेवनेन रोगः दूरीभवति, पुनश्च स्वादिष्टमपि वर्तते। अतः बालाः, जनाः, वृद्धाः सर्वे एव, कुमाराः, शिशवः सर्वे एतादृशम् औषधं सेवन्ते, यत् औषधं स्वादिष्टं भवेत्, यत् औषधं हितकरमपि भवेत्। अर्थात् संसारे सहृदयाः विद्वांसः हितकरम् औषधं स्वादिष्टं स्वादयुक्तम् औषधम् इव भवन्ति। अत्र स्वादिष्टस्य औषधस्य उदाहरणं
तदर्थम् अस्ति, बहु सुन्दरं दृष्टान्तः, बहु सुन्दरः दृष्टान्तः अत्र प्रदत्तः अस्ति। बहु सुन्दरम् उदाहरणं सामान्येन उदाहरणमाध्यमेन कविना एकं महत् तत्त्वं प्रतिपादितमस्ति। सत्यं मानेषिणः सन्ति न ते हितैषिणः, हितैषिणः सन्ति न ते मनीषिणः, सुहृत् च विद्वान्नपि दुर्लभो नृणां, सुहृत् च विद्वान्नपि दुर्लभो नृणां, यथौषधं स्वादु हितं च दुर्लभं, यथौषधं स्वादु हितं च दुर्लभं। नमो नमः।